परमेश्वर प्रत्यर्थं शुभाभ्यां शुभतिथौ शुभे शोभनमुहूर्ते अद्य ब्राह्मणके द्वितीयाब्दे रत्नाकल्प वयोष्ठते मन्वन्त्रे अष्टां विंशतो कलियुगे प्रथमपादे जम्बुद्वीपे भारत वर्षे भरतखण्डे मेरोगं दष्टवार्षिके व्यवहारिके प्रभाति सान्द्रे सौरवाणीने दष्टियागं संवत्सरमध्ये मंगलकरे विश्वासरामे संवत्सरे उत्तरागिने वसंत ऋतौ मेषमासे शुक्लपक्षे एकादश्यायां शुभतिथौ वासरगे वासरस्ये गुरुवासरे युक्तायां उत्तरे बलचित्रायां शुभनक्षत्रे शुभयोगे शुभकिरणे एवं धर्महार्थे काम्यमोक्षे शत्रुविधगे तस्सन्ताने शोभनाम् अवाक्यर्थम् आदित्यानां नवानां ग्रहाणां ग्रहस्य आनुकूल्याग अपुरर्थम् अत्र भगवतः मकापुरुषस्य आदिपुरुषस्य शक्तिये प्रेमास्य सप्तपादार भूलोके भुवर्लोके शुवर्लोके मकालोके तपोलोके शक्तिलोकानां प्रथमे वर्षे प्रथमे मासे प्रथमे पक्षे।